श्री पार्वतीपञ्चकम् धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनि सुरेश नितान्तकान्तकामिनी निशाचरेन्द्रमर्धिनी त्रिशूलशूलधारिणि मनोव्यथाविधारिणि शिवं तनोतु पार्वती भुजङ्गतल्पशायिनि महोग्रकान्तभामिनि प्रकाशपुञ्जदामिनि विचित्रचित्रकारिणि प्रचण्डशत्रुधर्षिणि दयाप्रवाहवर्षिणि सदा सुभाग्यदायिनि शिवम् तनोतु पार्वती प्रकृष्टसृष्टिकारिका प्रचण्ड पिनाकपाणिधारिक गिरीशृङ्गमालिका समस्तभक्तपालिका पीयूषपूर्णवर्षिका कुभाग्यरेकमार्जिका शिवं तनोतु पार्वती तपश्चरीकुमारिका जगत्परा प्रहेलिका विशुद्धभावसाधिका सुदासरित्प्रवाहिका प्रयत्नपक्षपोषिक सदार्तिभावतोषिक क्षणिग्रहादितर्जिक शिवं तनोतु पार्वती शुभङ्करि शिवङ्करी विभाकरी निशाचरि समस्त धराचरि समस्तसृष्टिसञ्चरी ृगाङ्कमौलि सुन्दरि सदोग्रतापसञ्चरि शिवं तनोतु पार्वती पार्वती पञ्चकम् नित्यं धीयते या कुमारिका दुष्कृतं निखिलं हत्वावरं, हत्वा वरम् प्राप्नोति सुन्दरम् हे गौरी शङ्करार्थाङ्गी यथा त्वम् शङ्करप्रिया तथा माम् कुरु कल्याणी कान्तकान्ताम् सुदुर्लभाम् विनोदमोदमोदितादयोदयोज्ज्वलान्तरा निशुम्भशुम्भदम्भधारणे सुधारुणारुणा अखण्डगण्डदण्डमुण्डमण्डली विमण्डित प्रचण्डचण्डरश्मिरश्मिराशिशोभिता शिवा अमन्दनन्दिनन्दिनी धराधरेन्द्रनन्दिनी प्रतीर्णशीर्णतारिणी सधार्यकार्यकारिणी तदन्धकान्तकान्तकप्रियेश का कान्तकान्तक का मुरारि कामचारि काममारिधारिणी शिव अशेषवेशून्यदेश गणेशदेवतेशेषनिर्निमेष वीक्षित जितश्वशिञ्जितालिकुञ्जपुञ्जमञ्जुगुञ्जित समस्तमस्तकस्तिता निरस्तकामकस्तव स सम्भ्रमम् भ्रमम् भ्रमम् भ्रमन्ति मूढमानव मुदा बुधा विहाय धावमानमानसः अधीनधीनहीनवारिहीनमीनजीवन वारिहीनमीन ददातु शम् वशं वधार्तमाशिषम् विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य निराश्रयाश्रयाश्रयेश्वरी सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी इति श्रीपार्वतीपञ्चकस्तोत्रम्